रामस्तु पुनरालक्ष्या रामस्तु पुनरालक्ष्या रामस्तु पुनरालक्ष्या नागरस्य जनस्य च नागरस्य जनस्य च रामस्तु पुनरालक्ष्य नागरस्य जनस्य च रामस्तु पुनरालक्ष्य नागरस्य जनस्य च रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्र गमनमेकाग्रो तत्र गमनमेकाग्रो तत्र गमनमेकाग्रो दण्डकान् प्रविवेशः दण्डकान् प्रविवेशः दण्डकान् प्रविवेशः तत्र गमनमेकाग्रो दण्डकान् प्रविवेशः तत्र गमनमेकाग्रो दण्डकान् प्रविवेशः तत्र गमनमेकाग्रो दण्डकान् प्रविवेशः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्र गमनमेकाग्रो दण्डकान् प्रविवेशः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्र गमनमेकाग्रो दण्डकान् प्रविवेशः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्र गमनमेकाग्रो दण्डकान् प्रविवेशः।